ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ मम आग्ने वर्चो विहवेष्वस्तु वयं त्वेन्धा आनास्तन्वं पुषेम मह्यं नमन्तां प्रदिशश्च तस्रस्त्वयाध्यक्षेण पृतना जयेम। मम देवा विहवे सन्तु सर्व इन्द्रवन्तो मरुतो विष्णुरग्निः। ममान्तरिक्षमुरुलोकमस्तु मह्यं वातः पवतां कामे अस्मिन्। मयि देवा द्रविणमायजन्तां मय्याशीरस्तु मयि देवहूतिः। दैव्याहोता आरोवनुषन्त पूर्वेरिष्टास्याम तन्वा सुवीराः। मह्यं यजन्तु मम यानि हव्याकोतिः सत्या मनसो मे अस्तु। ये नो मानिगा अङ्कतमच्चनाहं विश्वे देवासो अधिवोचतानः। देवे षडुर्वीरुरुनः कृणोत विश्वे देवास इह वेरयध्वं। माहा अस्महि प्रजया मातनूभिर्मारधामद्विषते सोमराजन्। अग्ने मन्युं प्रतिनुदन् परे एषामदब्धो गोपाः परिपाहिनस्त्वं प्रत्यञ्चो ओयन्तु निगुतः पुनस्ते एमैषा आञ्चित्तं प्रबुधां विनेशत। धाता धातॄणां भुवनस्य यस्पतिर्देवं त्रातारमभिमातिशाहम्। इमं यज्ञमश्विनोभा बृहस्पतिर्देवाः पान्तु यजमानं न्यर्थात्। उरुव्यचा नो महिषः शर्मयं सदस्मिन् हवे पुरुहूतः पुरुक्षुः। स नः प्रजायै हर्यश्वमृळयेन्द्रमानो रीरिषो मा परा आदाः। येन सपत्ना अपते भवन्त्विन्द्राग्निभ्यामवबाधामहेतान्। वसवो रुद्रा आदित्या उपरिस्पृशं मोग्रञ्चेत्ता आरमधिराजमक्रन्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।